प्रधानमंत्री नरेंद्र मोदी अद्य दिवसे 11:15 आकाशवाण्यां मन की बात इति कार्यक्रमे देश-विदेशेषु जनैः सह स्वविचारान् प्रस्तुयात्। एष कार्यक्रमः आकाशवाण्याः दूरदर्शनस्य च सर्वासु वाहिनीषु प्रसारितः भवेत्। गृहमन्त्रिणः अमितशाहस्य मध्यप्रदेशनिर्वाचनमालक्ष्य प्रवासकार्यक्रमः अद्य द्वितीयं दिनं तदीयप्रवासस्य। भोपाल, खजुराहो, रीवा, उज्जैन इत्येतेषु नगरेषु निर्वाचनप्रचाराय असौ अद्य सन्नद्धः। अपरत्र कांग्रेस दलं समेत्य अन्यानि राजनीतिकदलानि अपि रतानि। छत्तीसगढ़ राज्ये निर्वाचनप्रचारः चरमस्तरे। भाजपादलाध्यक्षः जेपी नड्डा इत्यसौ अथ कांग्रेस दलस्य वरिष्ठनेता राहुल गांधी अपि स्वप्रत्याशीनां समर्थने मतदानाय कुर्याताम् आह्वानम्। मेरी माटी मेरा देश इत्येतदभियानमालक्ष्य राज्येभ्यः केन्द्रशासितप्रदेशेभ्यः अमृतकलशप्रापणं दिल्ल्यां जायमानम्। प्रधानमन्त्री नरेंद्र मोदी अक्टोबर मासस्य 31 दिनाङ्के अभियानस्य एतस्य समापनकार्यक्रमं सम्बोधयेत्। इस्राएल देशस्य धरागताक्रमणेन सह एव इस्राएल हमास इत्येतयोः मध्ये संघर्षः द्वितीयचरणे। नेतन्याहू इत्येतेन उक्तं हमास इत्येतस्य समूहस्य पराजयः इस्राएल देशस्य अस्तित्वपरीक्षणमात्रम् इति। अथ क्रीडावार्तासु अन्ताराष्ट्रिय क्रिकेट परिषदः एकदिवसीय विश्वचषक प्रतियोगितायाम् अद्य भारतस्य संघट्टः इंग्लैंड दल विरुद्धम्। ह्यः ऑस्ट्रेलिया दलेन तावत् न्यूजीलैंड दलं रोमाञ्चपूर्णे संघट्टे 5 धावनाङ्कैः पराजितम्। नीदरलैंड्स दलेन अपि बांग्लादेश दलं 87 धावनाङ्कैः पराभूतम्। अथ गोवा राज्ये 37 संख्याक राष्ट्रिय क्रीडायोजने क्रीडकानां भद्रतरं प्रदर्शनं जायमानम्। अद्य एतस्य क्रीडायोजनस्य चतुर्थे दिने एक्वेटिक्, टेबल टेनिस्, वेट्लिफ्टिंग इत्येताः क्रीडाः समेत्य अन्यासु क्रीडासु क्रीडकाः स्वसामर्थ्यं प्रदर्शयेयुः। साम्प्रतम् एतासु क्रीडासु महाराष्ट्रं शीर्षस्थाने समारूढम्। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमन्त्री नरेंद्र मोदी अद्य दिवसे 11:15 आकाशवाण्यां मन की बात इति कार्यक्रमे देश-विदेशेषु जनैः सह स्वविचारान् प्रस्तोष्यति। एषा मासिक रेडियो कार्यक्रमस्य 1/8 श्रृंखला अस्ति। एष कार्यक्रमः आकाशवाण्याः दूरदर्शनस्य च सर्वासु वाहिनीषु प्रसारितः भवेत्। कार्यक्रमः एषः वेबफलके न्यूज़ ऑन AIR मोबाइल ऐप इत्यत्र अपि प्रसारितः स्यात्। आकाशवाण्याः दूरदर्शन समाचारस्य, प्रधानमन्त्री कार्यालयस्य, सूचना प्रसारण मन्त्रालयस्य च यूट्यूब वाहिनीषु अपि मन की बात इति कार्यक्रमस्य जीवत् प्रसारणं भवेत् एव। पञ्चराज्येषु विधानसभा निर्वाचनार्थं सर्वेषां दलानां प्रचाराभियानं सवेगं जायमानमस्ति। केन्द्रीय गृहमन्त्री अमितशाहः मध्यप्रदेशस्य निर्वाचनयात्रायाम् अस्ति। अमितशाहः अद्य यात्रायाः द्वितीयदिवसे नैकेषु कार्यक्रमेषु भागग्रहणं कुर्यात्। सः भोपालं सम्प्राप्य राजाभोज इत्यस्य प्रतिमामुद्दिश्य माल्यार्पणमपि कुर्यात्। ततः खजुराहो इत्यत्र सागरसंभागीयोपवेशनस्य अध्यक्षतां कर्तुं तदीयः कार्यक्रमः। एतेन सहैव रीवा जनपदे अपि रीवा शहडोल संभागीयोपवेशने असौ सम्मिलितः भवेत्। सममेव उज्जैननगरे एकां जनसभाम् अपि अमितशाहः सम्बोधयेत्। तत्रैव उज्जैन संभागीयोपवेशने अपि असौ सम्मिलितः स्यात्। छत्तीसगढ़ विधानसभा निर्वाचनाय सर्वाणि दलानि पूर्णबलेन कार्यं कुर्वन्ति। भाजपादलाध्यक्षः जेपी नड्डा अद्य छत्तीसगढ़े नैकेषु कार्यक्रमेषु भागग्रहणं कुर्यात्। जेपी नड्डा डोंगरगढ़ विधानसभायां जनसभामपि सम्बोधयेत्। तत्रैव खैरागढ़े रथयात्रायामपि असौ सम्मिलितः भवेत्। पंडरिया इत्यत्रापि जेपी नड्डा जनसभां सम्बोधयेत्। तत्रैव कांग्रेस नेता राहुल गांधी राजनांदगांव इत्यत्र अपि च कवर्धायां विशाल जनसभां सम्बोधयेत्। इतः पूर्वं ह्यः कांग्रेस नेता राहुल गांधी कांकेर जनपदस्य भानुप्रतापपुरे जनसभां सम्बोधयेत्। निर्वाचन आयोगः 80 वर्षवयोवधिकानां वरिष्ठनागरिकाणां कृते अथ 40% संख्याकानां दिव्यांगजनानां कृते च गृहात् उत प्रैषमतपत्रेण मतदानसौविध्यं प्रदास्यति। आयोगेन कथितं यत् एषा सुविधा अनुपस्थितमतदातृभ्यः विकल्परूपेण प्रदास्यते। अनुपस्थितमतदातारः प्रैषमतपत्रस्य प्रयोगाय मतदानाधिकारिणः
आवेदयितुं शक्नुयुः। मेरी माटी मेरा देश इत्येतद् अभियानमालक्ष्य 38 राज्येभ्यः केन्द्रशासितप्रदेशेभ्यः च अमृतकलशप्रापणं दिल्ल्यां जायमानमस्ति। अक्टोबर् मासस्य 31 च दिनाङ्के कर्तव्यपथे आयोजयिष्यमाणे मेरी माटी मेरा देश इत्यस्य द्विदिवसीय समापनकार्यक्रमे तत्र 20,000-अधिकानाम् अमृतकलशयात्रिणाम् आगमनस्य सम्भावना अस्ति। प्रधानमन्त्री नरेन्द्र मोदी अक्टोबर् मासस्य 31 दिनाङ्के अभियानस्य एतस्य समापनकार्यक्रमं सम्बोधयेत्। सांसद भारत दर्शन योजनान्तर्गतं हिमाचल प्रदेशस्य सांसदस्य अनुराग ठाकुरस्य संसदीय क्षेत्रात् 21 बालाः सामान्य पुस्तकीयाध्ययनम् अतिरिच्य देशभ्रमणस्य उद्देश्येन सह भारत दर्शनार्थं निर्गताः सन्ति। एते बालाः पूर्वं राजधानीं नवदिल्लीं प्राप्ताः, ततः गुजरात राज्यं सम्प्राप्ताः। ततः तत्रैव एतैः बालैः स्टेच्यू ऑफ यूनिटी इत्यस्य नाम विश्वस्य सर्वतः उच्चतमप्रतिमायाः दर्शनं कृतम्। प्रधानमन्त्री नरेन्द्र मोदी दृश्य श्रव्य तंत्र माध्यमेन 51,000-तः अपि अधिकसंख्याकेभ्यः नवनियुक्तकर्मचारिभ्यः नियुक्तिपत्राणि वितरितवान्। एतानि नियुक्तिपत्राणि 37 स्थानेषु आयोजितासु आजीविकामेलासु वितरितानि अभवन्। ध्यातव्यमस्ति यत् आजीविकामेलिका योजनं देशे आजीविका सर्जनाय सर्वोच्च प्राथमिकतां प्रदातुं प्रधानमन्त्रिणः प्रतिबद्धता प्रदर्शकं सोपानमात्रमस्ति। नवनियुक्तेभ्यः कर्मचारिभ्यः कर्मयोगी प्रारम्भ माध्यमेन प्रशिक्षणावसराः अपि प्राप्यन्ते। कर्मयोगी प्रारम्भ इत्येतत् अध्यन्तर्जालपरं सौविध्यमस्ति, येन कश्चिदपि केनचिदपि अध्यन्तर्जालसौविध्यसंयुतेन उपकरणेन संयुता सता 50,000-अधिक-700 अधिकानाम् अध्यन्तर्जालपराणां शिक्षणपाठ्यक्रमाणां लाभः वाप्तुं शक्यते। प्रधानमन्त्री मोदी उक्तवान् यत् प्रशासनेन आजीविका क्षेत्रगत प्रवेशप्रक्रियासु परिवर्तनं कृतमस्ति। सः अवदत् यत् कर्मचारी चयनायोगः हिन्द्याङ्ग्लभाषै समेत्य अन्यासु 13 भाषासु अपि आजीविका क्षेत्रगत परीक्षाम् आरब्धवान् अस्ति इति। प्रधानमन्त्री नरेन्द्र मोदी चित्रकूट प्रवासावधौ श्री तुलसीपीठ परिसरस्थिते मन्दिरे पूजां कृतवान्। तत्रैव संस्कृत महाविद्यालयस्य अवलोकनं कृत्वा जगद्गुरु रामभद्राचार्यमपि तुलसीपीठन्यासे मिलितवान्। तत्रैव प्रधानमन्त्री एकस्मिन् विशिष्टे समारोहे अपि सहभागितां कृतवान्, यत्र सः जगद्गुरु रामभद्राचार्येण लिखितानां ग्रन्थानां विमोचनं विहितवान्। ध्यातव्यमस्ति यत् जगद्गुरु रामभद्राचार्यस्य अष्टाध्याय्यां वृत्तित्रयस्य, रामानन्दाचार्यचरितस्य अथ च भगवान् श्रीकृष्ण की राष्ट्रलीला इत्येतस्य च आहत्य ग्रन्थत्रयस्य विमोचनं प्रधानमन्त्री अकरोत्। दो मित्र हैं। सांसारिक दृष्टि में लोक में मेरे मित्र हैं नरेंद्र भाई मोदी। ये कोई चाटुकारिता नहीं। भारत के यशस्वी प्रधानमंत्री नरेंद्र भाई मोदी और अलौकिक मित्र हैं भगवान श्री कृष्ण। प्रधानमन्त्री एतस्मिन् कार्यक्रमे संस्कृतभाषां प्रशंसितवान् अथ देशस्थितानां संस्कृतविरोधिनाम् आलोचनां विहितवान्। प्रधानमन्त्री उक्तवान् एतस्याः संस्कृतभाषायाः उपेक्षाकर्तारः पुनः शासनं नैव प्राप्नुयुः इति। गुलामी के 1000 साल के कालखंड में भारत को तरह तरह से जड़ों से उखाड़ने का प्रयास हुआ। इन्हीं में से एक था संस्कृत भाषा का पूरा विनाश। हम आजाद हुए, लेकिन जिन लोगों ने गुलामी की मानसिकता नहीं गई, वो संस्कृत के प्रति वैर भाव पालते रहे। कहीं कोई लुप्त भाषा का कोई शिलालेख मिलने पर ऐसे लोग उसका महिमा वर्णन करते हैं, लेकिन हजारों वर्षों से मौजूद संस्कृत का सम्मान नहीं करते। दूसरे देश के लोग मातृभाषा जाने तो ये लोग प्रशंसा करेंगे, लेकिन संस्कृत भाषा जानने को ये पिछड़ेपन की निशानी मानते हैं। इस मानसिकता के लोग पिछले 1000 साल से हारते आ रहे हैं और आगे भी कामयाब नहीं होंगे।
पश्चिमबंगालराज्ये सार्वजनिक भोज्य पदार्थ वितरण प्रणाल्यां भ्रष्टाचार सम्बद्धे प्रकरणे मन्त्रिणः ज्योतिप्रिय मलिकस्य निगडनानन्तरं केन्द्रीय मन्त्री निशीथ प्रामाणिकः उक्तवान् यत् यदि कश्चित् अपराधं करोति तदा तस्मै दण्डविधानेन असौ युक्तः भवति एव। तेन एतदपि उक्तं यत् किमपि जायमानम् अस्ति तत्सर्वं निष्पक्षसंस्थाभिः विधीयमानमस्ति, अथ चिरादेव तथ्यं सर्वसमक्षम् उद्घाटितं स्यात्। विदेश राज्यमन्त्री वी मुरलीधरन् इत्यसौ कांगो गणराज्यस्य यात्रायामस्ति। वी मुरलीधरन् इत्यसौ ब्राज़ाविल नगरे थ्री बेसिन्स इत्याख्यं शिखरसम्मेलनमतिरिच्य कांगो गणराज्यस्य राष्ट्रपतिपदासीनेन डेनिस सस्सो इंगासो इत्येतेन सह सम्भाषणं विहितवान्। अस्मिन् अवसरे सः शिखरसम्मेलनस्य सफलतार्थं शुभकामनाम् अपि प्रदत्तवान्। अन्ताराष्ट्रिय क्रिकेट परिषदः एकदिवसीय विश्वचषक प्रतियोगितायाम् ऑस्ट्रेलिया दलेन न्यूजीलैंड दलं ह्यः रोमाञ्चपूर्णे संघट्टे 5 धावनाङ्कैः पराजितम्। ऑस्ट्रेलिया दलेन विजयाय 89+300 धावनाङ्कानां लक्ष्यं निर्धारितम् आसीत्। यदीयमनुसरणं कुर्वता न्यूजीलैंड दलेन अन्ततः 83+300 धावनाङ्काः एव अर्जिताः। अन्तिमे निर्धारिते च कन्दुके षट्कस्य आवश्यकता आसीत्, परं न्यूजीलैंड पक्षतः एतत् सम्भवं न जातम्। विश्वचषक प्रतियोगितायां ह्यः द्वितीये द्वन्द्वे नीदरलैंड्स दलेन बांग्लादेश दलं 87 धावनाङ्कैः पराजितम्। एतस्यां प्रतियोगितायां नीदरलैंड्स दलस्य एषः द्वितीयः जयः आसीत्। प्रियवीक्षकाः, वार्तावली कार्यक्रमस्य अभिनवाङ्कस्य पुनः प्रसारणम् अद्य 7:30 भवितुं शक्नोति। भवन्तः तत्र द्रष्टुम् अर्हन्ति एतस्याः वार्ताप्रसारणात् पश्चात्। तावत् एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।